वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्यः अस्मि। सम्प्रति नागेशोपाध्याय प्रणीत वैयाकरण सिद्धान्त लघुमञ्जूषां समाश्रित्य यत् पंचदशपत्रं सुबर्थविचारसम्बद्धं वर्तते तत्र बहिर्योगे पंचमी सिद्धिप्रकारः तथा पंचम्यपाङ् परिभिः इति सूत्रार्थविचारः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, बहिःशब्दयोगे पंचमी विभक्ति सिद्धि प्रकारः, पंचम्यपाङ् परिभिः इति सूत्रस्य लघु व्याख्यानं, लघुमञ्जूषारीत्या एतत् सूत्रार्थस्य विचारः, कालदेशभेदेन मर्यादा द्विविधा इति एवं अभिविधिरपि कालदेशभेदेन द्विविधः भवति इत्येवमाद्याः अंशाः अत्र मुख्याः भवन्ति अस्मिन् पाठे। एतत् पाठसम्बद्धतया किञ्चित् प्रस्तावना आदौ क्रियते पाठारम्भात् प्राक्। पूर्वतने पाठे अन्यारादित्रर्थे दिक्शब्दाञ्चोत्रपदाजाहि इति सूत्रसम्बन्धि विचारः कृतः। तत्र चैत्रात् पूर्वो माघः, कृष्णात् परो अर्जुनः, प्रयागादुत्तरं काशी इत्यादौ पंचमी विभक्त्यर्थः विचारितः। ततः प्रभृति शब्दयोगे पंचमी विधायकस्य कस्यचिदपि वचनस्य अभावेपि कार्तिक्याः आग्रहायणी मासे इति प्रयोगदर्शनेन भाषप्रयोगदर्शनेन प्रभृत्यर्थयोगे पंचविभक्तिः सिद्ध्यति इति प्रतिपादितम्। तत्र प्रभृत्यर्थयोगे इति कथनेन आरभ्य इति शब्दयोगे पंचविभक्तिः प्रवर्तते इत्युक्तम्। विशिष्य आरभ्य इति शब्दस्य योगे तु विभक्तित्रयं प्रवर्तते इति प्रोक्तं। यथा पंचमी विभक्तिः, द्वितीया विभक्तिः, सप्तमी विभक्तिश्च इत्येवं विभक्तित्रयं प्रवर्तते तत्र उक्तम्। भवादारभ्य सेव्यो हरिः इत्यादौ उपपदपञ्चमी इति कैयटादयः प्राचीनाः आशेरते, किन्तु कारकपञ्चमी एषा इति नागेशाशयस्य निरूपणं। तदवसरे नागेशोपाध्यायेन प्रयुक्तस्य इत्यलम् इत्यंशस्य विवरणम् इत्यादयः अंशाः अतीते पाठे प्रस्तुताः। उपोद्घात सम्प्रति उपोद्घातरूपेण नाम एतत् पाठसम्बद्धतया उपोद्घातरूपेण किञ्चित् उच्यते। अत्र बहिर्योगे पंचमी सिद्धिप्रकारः इति आद्यः अंशः। अयं पाठः द्वेधा विभक्तः। कथं बहिर्योगे पंचमीविभक्तिसिद्धिप्रकारः इत्येकः अंशः, अपरः अंशस्तु पंचम्यपाङ् परिभिः सूत्रस्य व्याख्यानम्। अत्र इतः पूर्वं यथा उक्तं प्रभृतिशब्दयोगे पंचमी विधानस्य कस्यचिद्वचनस्य अभावेपि भाष्यकारप्रयोगात् पंचमी इति यथा तत्र उक्तम्, एवमेव बहिर्ग्रामात् बहिर्वनात्
इत्येवमादिषु प्रयोगेषु बहिःशब्दयोगे पंचमीविभक्तिः श्रूयते, किन्तु बहिर्योगे पंचमी विधायकं वचनं किमपि नास्ति। अथापि ज्ञापकत्वं किंचित् आश्रित्य बहिःशब्दयोगे पंचमीविभक्तिः सिद्ध्यति कथम् इत्यंशः अत्र पाठे निरूपयिष्यते। ततः परं पंचम्यपाङ् परिभिः इति सूत्रस्य लघु व्याख्यानं कृत्वा तदनन्तरं लघुमञ्जूषोक्तदिशा अस्य सूत्रस्य अर्थः विचारयिष्यते। एवं मर्यादा कालकृता देशकृता इति द्विविधा इति, अभिविधिरपि कालदेशभेदेन द्विविधः इति दैविध्यमत्र प्रदर्श्यते। एवं स्थिते यावच्छब्दयोगे द्वितीया विभक्तेः प्रवृत्तिः इत्येवमाद्याः अंशाः अत्र विचारयिष्यन्ते इति उपोद्घातरूपेण इदमुक्तं। सम्प्रति पाठे द्रक्ष्यामः। अपपरिबहिरञ्चवः पंचम्या इति सूत्रम्। अव्ययीभावसमासविधायकमिदं सूत्रम्। नाम अप परि बहिस् अंचु नाम अंचोत्तरपदम् इत्यर्थम्। एते चत्वारः पंचम्या पंचमी विभक्त्यन्तेन समस्यन्ते, सः अव्ययीवः समासः इत्यर्थः। अत्र सूक्ष्मतया विलोकनीयं, चत्वारः अंशाः अस्मिन् सूत्रे सन्ति। अप परि बहिस् अंचोत्तरपदम्। नाम एते पंचम्यन्तेन समस्यन्ते इति। अत्र अप परि इति द्वयोः अव्यययोः योगे पंचम्यपाङ् परिभिः इति सूत्रेण पंचमीविभक्तिः उक्ता। नाम अप आङ् परि इत्येतैः योगे पंचमीविभक्तिर्भवति। यथा अप विष्णोः, अप इति शब्दस्य योगः अस्ति इति हेतोः विष्णुशब्दात् पंचमी। तेन अत्र जागृते विलोकितं। नाम कारकप्रकरणे यत् सूत्रं वर्तते पंचम्यपाङ् परिभिः इति, नाम अप परि इत्यनयोः प्रकृते तदुभयं स्वीक्रियते। अप परि इत्यनयोः योगे पंचमीविभक्तिर्भवति यथा अपविष्णोः। सम्प्रति अपपरिबहिरञ्चः पंचम्या इति सूत्रेण इदमुभयम् अपपरि इत्येतदुभयं पंचम्यन्तेन समस्यते इति अत्यन्तं युज्यते। कुतः? पंचम्यपाङ् परिभिः इति सूत्रेण अपपरि इत्यनयोः पंचमी विभक्तिः तत्र प्रवर्तते इति। अतः तत्र समासे कृते अपपरिहञ्चः पंचमी इति सूत्रेण समासे कृते अपविष्णु संसारः परिविष्णु संसारः इत्येवं रीत्या अप परि बहिषु अंचोत्तरपदम् इत्येतेषु चतुर्षु अंशेषु अप परि इत्यनयोः विषये अव्ययीभावसमासविधाने नास्ति किंचित् बाधकम्। इतरद्वयम् अवशिष्टं तत्र द्रक्ष्यामः। एवं स्थिते अंचोत्तरपदयोगे अन्यारादितरर्थे दिक्शब्दांचोत्तरपदाजाहि युक्ते। अंचोत्तरपदयोगे पंचमीविभक्तिः उक्ता अन्यारादि सूत्रेण। यथा प्राक् ग्रामात् प्रत्यक् ग्रामात्। प्राक् इति पूर्वतने पाठे प्रक्रिया उक्ता। नाम प्रा इत्युपसर्गपूर्वक अंचुगतिपूजन इत्यस्मात् धातोः क्विप् प्रत्यये कृते क्विबन्तोऽयं शब्दः अंचोत्तरपदकः प्राक् इति। अतः अंचोत्तरपदयोगमाश्रित्य ग्रामशब्दात् पंचमीविभक्तिर्भवति प्राक् ग्रामात् प्रत्यक् ग्रामात्। इदानीं पुनः अव्ययीभावसमाससूत्रं प्रति गच्छामः। अप परि बहिरञ्जः पंचम्य अंचोत्तरपदं यत्र वर्तते तत् पंचम्यन्तेन समस्यते। यथा प्राक् वनम्। इदानीं प्राक् ग्रामात् प्राग् वनात् इति यदा जातं पंचम्यन्ते, तेन सह तत्र समासे कृते प्राग्वनं प्राग्ग्रामम् इत्येवं रीत्या सिद्ध्यति इति। चतुर्षु अंशेषु
त्रयाणाम् अंशानां विषये पूर्णता संपन्न। कुत्र? अपविषये, परिविषये, अंचोत्तरपदविषये च अविभासमस्य विधानम् अत्यन्तं सुष्ठु संगच्छते पंचम्यन्तेन। यतोहि त्रिष्वपि पूर्वोक्तेषु पंचविभक्तेः विधानं वर्तते इति हेतोः तत्र अविभासमस्य धर्म संगच्छते, नास्ति शंका। किन्तु तत्र चतुर्षु एकः अंशः अवशिष्टः, बहिःशब्दः। बहिःशब्दयोगे पंचमी विभक्ति विधायकं वचनं किमपि नास्ति। किन्तु पाणिनिः भगवान् सूत्रकारः तत्र बहिस् इत्येतत् अव्ययं पंचम्यन्तेन सह समस्यते इति विदधाति। पंचम्यन्तेन बहिःशब्दयोगे अविभावसमासं विदधाति। तस्मात् ज्ञापकात्, नाम कस्यचिदपि पंचमी विधायकस्य वचनस्य अभावेपि पंचमी विभक्त्यन्तेन योगे अविभावसमासः प्रवर्तते इति यदुक्तं तत् व्यर्थं। व्यर्थं सत् किं ज्ञापयति? तद्विधानं व्यर्थं। व्यर्थं सत् किं ज्ञापयति इत्युक्ते सामर्थ्यात्। नाम पंचमी विभक्त्यन्तेन इदं समस्यते इति विधान सामर्थ्यात् पंचमी अनुमीयते, तेन वनात् बहिः इति बहिःशब्दयोगे पंचविभक्ति सिद्ध्यति वनात् बहिः। यदा समासः क्रियते बहिर्वनम्। अत्र कथं प्रक्रिया इत्युक्ते एकत्र पश्यामः, तेन सर्वत्रापि ज्ञायते। इदानीं वन नसि बहिस् अपपरि बहिरञ्चवः पंचम्या इति सूत्रेण अविभावसमासः विधीयते। यदा अविभावसमासः कुर्तद्धितसमासाश्च इति सूत्रेण समुदायस्य प्रातिपदिकसंज्ञा, सत्यां प्रातिपदिकसंज्ञायां सुपो धातुप्रासूत्रेण सुब्लुक् नाम ङसि इत्यस्य लुक् जातः, वन बहिस् इति वर्तते। इदानीम् अपपरि बहिरञ्चवः पंचम्य इति सूत्रे पदद्वयं वर्तते। तत्र प्रथमा विभक्त्यन्तं पदं भवति अपपरि बहिरञ्चवः इति। अतः प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण बहिस् शब्दस्य उपसर्जनसंज्ञा, तेन उपसर्जनं पूर्वमिति सूत्रेण बहिःशब्दस्य पूर्वनिपाते कृते बहिषु वन सकारस्वृते कृते बहिर्वन इति जातम्। इदानीम् अव्ययीभावश्च इति सूत्रम् अव्ययं स्यात् इति भवतु। यदा अव्ययं भवति सोजगुणसूत्रेण प्रथमाविभक्तिवचने सुप्रति कृते सति बहिर्वन सु, अव्ययादाप्सुप इति सूत्रेण सुपः लुक् प्राप्तः। किन्तु नाव्ययीभावाद् उतोत्तमपञ्चम्या इति सूत्रेण लुकं बाधित्वा सुस्थाने अम् आदेशः क्रियते। बहिर्वन अम्, अमिपूर्वसूत्रेण पूर्वपि कृते बहिर्वनम् इति सिद्ध्यति। अत्र एतावत् वनाद् बहिः इति व्यस्ते प्रयोगः, समासे बहिर्वनम्। अत्र विभाषा इत्यधिकारः वर्तते इति हेतोः समासस्य वैकल्पिकत्वं। समासपक्षे बहिर्वनं, समासाभावे वनाद् बहिः इति। एवं स्थिते बहिःशब्दयोगे पंचमी विभक्तिः कथं साधिता इत्युक्ते ज्ञापकात् साधिता। ज्ञापकसिद्धं न सर्वत्र इत्येका परिभाषा। यद्यत् कार्यं ज्ञापकेन सिद्धं भवति, नाम अनुमानप्रमाणेन सिद्धं भवति, तत् कार्यं सर्वत्र न प्रवर्तते। इदानीं किं जातं? बहिःशब्दयोगे पंचम्याः विधानं कथमित्युक्ते आनुमानिकम्, अर्थात् ज्ञापकसिद्धम्। इदं सर्वत्र न प्रवर्तते, इदं पंचमी विधानं सर्वत्र नास्ति इति कथनादेव मणिबन्धादाकनिष्ठं करस्य करभो बहिः इत्यमरकोशः। अत्र वस्तुतः बहिःशब्दयोगे पंचम्यां करात् इति पंचमी भवेत्, किन्तु बहिःशब्दयोगे पंचम्याः विधानं ज्ञापकसिद्धमिति हेतोः ज्ञापकसिद्धं न सर्वत्र। अतः क्वचित् पंचमी न प्रवर्तते, तेन षष्ठ्यां करस्य इति भवति। ग्रामाद् बहिः
एतावत्पर्यन्तं बहिःशब्दयोगविधानं कथं भवति इति स्थूलतः अस्माभिः विचारितं। लघुमञ्जूषाग्रन्थः न स्पृष्टः एतावत्पर्यन्तं। सामान्यतः सिद्धान्तकौमुद्यादिग्रन्थानुसारेण अधीतं। सम्प्रति लघुमञ्जूषारीत्या बहिर्योगे पञ्चमे सिद्धिप्रकारः विचार्यते। ग्रामाद् बहिः बहिःशब्देन समभिव्याहृतपदार्थतावच्छेदक अनधिकरण तत्सन्निहितदेशः तत्स्थवस्तु च बहिष्ट्वेन उच्यते। बहिर्योगे पंचमी समास विधान सामर्थ्यात् तद्योगे पंचमी बहिष्ट्वञ्च नियतम् अवध्याकांक्षम् इति पंचम्यर्थः। नाम पूर्वं लघुव्याख्याने दुक्तं स एव अर्थः अत्र वर्तते, किन्तु किं नाम बहिष्टं, बहिःशब्दार्थः कः इत्यंशः अत्र अधिकतया विचारितः। बहिःशब्दसमभिव्याहृतं पदं नाम ग्रामाद् बहिः इत्यत्र ग्राम इति पदं, तदवच्छेदकं नाम ग्रामावच्छेदकं ग्रामत्वं, तदधिकरणं पुनः ग्रामैव भवति। इदानीं बहिःशब्दसमभिव्याहृतं पदं नाम न समव्याहृतं युक्तम् इत्यर्थः। बहिःशब्देन युक्तं पदम् अस्मिन् वाक्ये किं ग्राम इति पदं, तदवच्छेदकं ग्रामत्वं, तदधिकरणं ग्रामत्वस्य अधिकरणं पुनः ग्राम एव। अनधिकरणं नाम अनाश्रयः कः इत्युक्ते ग्रामसन्निहितः वनादिः। तादृशदेशस्थं वस्तु नाम वने विद्यमानं यद्वस्तु इत्युक्ते वृक्षादिकम् इदमेव बहिष्पदेन उच्यते, नाम ग्रामात् बहिः इत्यादिषु। बहिः भावः बहिष्ट्वं, यथा घटस्य भावः घटत्वं, मनुष्यस्य भावः मनुष्यत्वं, तद्रीत्या बहिः इदं अव्ययं भवति हेतोः बहिः भावः इत्यस्मिन् अर्थे तस्य भावस्त्वतलौ इति सूत्रेण त्व प्रत्यये सति बहिस् त सकारस्य स्थाने षत्वं बहिष् त्व ष्टुनाष्टु इति सूत्रेण तकारस्य ष्टुत्वेन टकारे बहिष्त्वम् इत्युक्ते बहिर्भावः। पूर्वमुक्तं तदेव विवरिते अपपरि बहिरञ्चवः पञ्चम्या इति सूत्रेण पञ्चम्यन्तेन बहिःशब्दस्य अविभावसमास विधान सामर्थ्यात् तद्योगे पंचमी भक्तिर्भवति। सः अवधिरेव अत्र पंचम्यर्थः। ग्रामात् बहिर्वनम् इत्यत्र स एव अर्थः। ग्रामावधिकः तद्देशः तत्स्थं वस्तु च इति बोध। ग्रामात् बहिः इत्युक्ते पंचम्यावधित्वम् अर्थः। ग्रामावधिकस्तद्देशः तत्स्थं च वस्तु इत्यर्थः। एतावता बहिःशब्दयोगे पंचमी विभक्ति सिद्धिप्रकारः निरूपितः। सम्प्रति अस्मिन् पाठे अद्यतनपाठे द्वितीयः अंशः भवति पंचम्यपाङ् परिभिः इति सूत्रस्य लघुव्याख्यानम् आदौ क्रियते। अष्टाध्याय्यां द्वितीयाध्यायस्य तृतीये पादे दशमं सूत्रमिदं पंचम्यपाङ् परिभिः इति। अत्र कर्मप्रवचनीयुक्ते द्वितीया इति सूत्रात् कर्मप्रवचनीययुक्ते इति पदम् अनुवर्तते। अनन्तरम् अपाङ् परिभिः इति प्रकृतसूत्रे वर्तते। तथा च पंचमी इति पदमत्र अनुवर्तते। अपादाने पंचमी। किं जातमिदानीम् अप परि आङ् एतैः त्रिभिः कर्मप्रवचनीयोगे पंचमी विभक्तिः प्रवर्तते इति सूत्रार्थः। यथा अप हरेः संसारः परिहरेः संसारः इति। अपपरिवर्जने इति सूत्रम्। कर्मप्रवचने संज्ञा अनेन सूत्रेण विधीयते।
नाम वर्जने अर्थे अप परि इत्यनयोः द्वयोः अव्यययोः कर्मप्रवचने संज्ञा वर्तते इति। इदानीं किं जातं पंचम्यक्तां प्रभेदसूत्रेण प्रकृतसूत्रानुसारेण कर्मप्रवचनीयैः एतैः योगे पंचमी भवति इत्युक्तत्वात् अत्र अपहरेः परिहरेः संसारः नाम हरिं वर्जयित्वा अयं संसारः इति बोधः। एवं स्थिते सूत्रं कथं वर्तते? अप परि आङ् एतैः त्रिभिः कर्मप्रवचनैः योगे पंचमी। अप परि इत्यत्र उदाहरणं दत्तम्। अपहरेः संसारः परिहरेः संसारः। इदानीम् आङ् इत्यस्य विषये उदाहरणं प्रस्तूयते। आङ् मर्यादा वचने इति सूत्रं। नाम आङ् इति कर्मप्रवचने संज्ञको भवति कदा इत्युक्ते मर्यादा वचने इत्युक्तम्। अत्र किञ्चित् विचार्यते। इतः पूर्वम् अपपरिवर्जने ततः पूर्वम् अनुर्लक्षणे लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपरि इत्येवं रीत्या केवलं वर्जने अर्थे लक्षणे अर्थे इत्येवं रीत्या सर्वत्र वर्तते। तद्रीत्या अत्रापि सूत्रं कथं भवेत्? आङ् मर्यादायां तावदेव। नाम मर्यादा इत्यस्मिन् अर्थे आङ् इत्येतत् कर्मप्रयोजने संज्ञकं भवति तावतालं। किन्तु मर्यादा वचने इत्युक्तम्। अत्र वचनग्रहणसामर्थ्यात् व्यर्थं, किन्तु वचनग्रहणसामर्थ्यात् अन्योपि अर्थः अत्र स्वीक्रियते। कोऽसौ अर्थः इत्युक्ते अभिविधिः इत्यर्थः। तथा च मर्यादायामर्थे एवम् अभिविधौ इति च अर्थे आङ् इत्ययं कर्मप्रयोजने संज्ञको भवति इति। यदा आङ् इत्यस्य तस्मिन् अर्थद्वये तेन सूत्रेण कर्मप्रवचने संज्ञा उक्ता पंचम्यपाङ् प्रविहितसूत्रेण तत्र पंचविभक्तिर्भवति। यथा आ मुक्तेः संसारः नाम संसारं वर्जयित्वा मुक्तिः। अत्र किं जातं? मर्यादायामर्थे आङ् इति वर्तते हेतोः मुक्तिशब्दात् पंचमी। एवम् अभिविधौ अर्थे आ सकलात् ब्रह्म नाम ब्रह्म सकलम् इत्यत्र आ सकलात् ब्रह्म अभिविधौ अर्थे आङ् इत्यस्य कर्मप्रवचने संज्ञा सकलम् अभिव्याप्य ब्रह्म वर्तते इत्यर्थः। अत्र मर्यादा अभिविधिः इत्युक्ते बहुवारमिदमागतं। मर्यादा नाम तेन विना मर्यादा, अभिविधिर्नाम तेन सह इति। अत्र क्रमेण नाम आ मुक्तेः संसारः इत्यत्र मुक्तिं मर्यादीकृत्य संसारः वर्तते इति। एवम् आ सकलात् ब्रह्म इत्यत्र सकलम् अभिव्याप्य ब्रह्म वर्तते इत्येवंरीत्या बोधः जायते। इदानीं लघुमञ्जूषारीत्या सूत्रार्थः विचार्यते। अपहरेः परिहरेः संसारः इत्यत्र अपपरि उरुते शब्द समानार्थे हरिशब्दश्च तद्भक्तिपरः आ मुक्तेः संसारः। अत्र मर्यादा आङ् अर्थः। तत्र मर्यादा द्विविधा कालरूपा देशरूपा च। कालगतमर्यादात्वञ्च स्वोत्तरकालयोः स्वप्रागभावाधिकरणकालभवे यः समभिव्याहृतपदार्थः तदनधिकरणत्वं मुक्तिपदं तत्कालपरम्। मर्यादा मर्यादि भावः संबंधः आङ् द्योत्यः पंचम्यर्थः। आङ् मर्यादावचने इति सूत्रस्वरसात् मुक्तिमर्यादाकः संसारः इति बोधः। संसारे मुक्तिकालप्रागभावाधिकरणनिरूपित तद्भिन्नकाल और्तित्वविशिष्टव्यापकता बोधस्तु
आर्थः इति। अत्र प्रायः अर्धांशः सूत्रस्य लघुव्याख्याने अस्माभिः सूचितः। अथापि प्रकृते नागेशोपाध्यायेन कथमुक्तम् इति तदितरस्य अंशः नागेशोपाध्यायेन उक्तः इदानीं निरूपयिष्यते। अपपरिवर्जने, वर्जने अर्थे अपपरि इत्यनयोः द्वयोः अव्ययोः कर्मपरिचयसंज्ञा उक्ता। एवं आङ् मर्यादावचने इति सूत्रेण मर्यादायामर्थे अभिविधिः इत्यस्मिन्नस्य अर्थे आङ् इत्यस्य कर्मप्रवचनसंज्ञा उक्ता। एतत् त्रयाणाम् अव्ययानां द्वाभ्यां सूत्राभ्याम् अत्र कर्मप्रवचनसंज्ञा। अत्र अयमर्थः, अन्यथा विपरीतार्थः न स्वीकर्तव्यः। नाम सूत्रद्वयेन इति नार्थः। नाम अपपरि इत्यनयोः अपपरिवर्जने इति सूत्रेण, आङ् इत्यस्य मर्यादावचने इति सूत्रेण च कर्मपरिचयसंज्ञा विहिता। यदा एतेषां त्रयाणां कर्मप्रवचनसंज्ञा सिद्धा तदानीं पञ्चम्यपाङ्पर्भिः इति सूत्रेण एतैः कर्मप्रवचनैः योगे पञ्चविभक्तिः विहिता। उदाहरणानि पूर्वम् आगतानि। यथा अपहरेः संसारः, परिहरेः संसारः, आ सकलात् ब्रह्म, आ मुक्तेः संसारः इत्यादि। अत्र त्रयः अंशाः सन्ति। अप, आङ्, परि। सूचीकटाः न्यायेन आदौ अपपरिभ्यां योगे उदाहरणं दर्शितम्। सूचीकटाः न्यायेन इत्युक्ते अयं कश्चन न्यायः, कश्चन लौकिकन्यायः, कश्चन लोहकारः अस्ति। तत्सकाशे गत्वा वयं पृच्छामः, भोः एकां सूचीं निर्माय ददातु इति। अन्यः आगत्य पृच्छति, एकं कटाहं निर्माय ददातु इति। सः किं करोति इत्युक्ते, कटाहस्य निर्माणार्थं महान् कालः अपेक्ष्यते। सूच्याः निर्माणे तु स्वल्पे एव काले भविष्यति इति धिया आदौ सूचीं निर्माय तदनन्तरं लोहकारः सः कटाह निर्माणे प्रवर्तते। तद्रीत्या प्रकृते त्रयः अंशाः सन्ति। अप, परि, आङ्। अत्र अपपरि अंशद्वयं यद्वर्तते सूची सदृशं, नाम आङ् विषये किञ्चित् विस्तरेण विचारः वर्तते इति हेतोः आदौ सूचीकटाः न्यायेन अपपरिभ्यां योगे उदाहरणं दर्शितम्। यथा अपहरेः संसारः, परिहरेः संसारः। अत्र किञ्चित् विचार्यते। अपपरिवर्जने इति सूत्रं पूर्वमुक्तम्। अपच, अपश्च, परिश्च, अपपरि इति। इदानीम् अनयोर्द्वयोः यदा द्वन्द्वसमासः कृतः, द्वन्द्वे एकः नियमः अस्ति। द्वन्द्वे घि इत्येकं सूत्रं। नाम द्वयोः शब्दयोः यत्र द्वन्द्वसमासः, तयोः शब्दयोः मध्ये एकः घिसंज्ञकः अस्ति चेत् तस्य पूर्णिपातः भवति इति। यथा हरिहरौ, हरिश्च हरश्च। अत्र हरिशब्दस्य पूर्णिपातो वा हरशब्दस्य पूर्णनिपातो वा, नाम हरिहरौ इति वक्तव्यं वा, नो चेत् हरहरि इति वक्तव्यं वा चेत् वस्तुतः उभयथापि प्राप्नोति। किन्तु भगवता पाणिनिना कश्चन नियमः कृतः। द्वन्द्वे घि, द्वन्द्वसमासे घिसंज्ञकः शब्दः प्राक् प्रयोक्तव्यः। इदानीं हरिहरौ इत्यत्र शेषोघ्यसखीतसूत्रेण हरिशब्दस्य घिसंज्ञा वर्तते इति हेतोः तस्य पूर्णिपाते कृते हरिहरौ इति भवति। प्रकृते अप, परि इति द्वौ शब्दौ। यथा हरिशब्दः इकारान्तः ह्रस्वैकारान्तः वर्तते, परिशब्दोऽपि। इति हेतोः शेषोघ्यसखीतसूत्रेण
अस्यापि परिशब्दस्य घिसंज्ञायां तस्य पूर्णिपाते कृते पर्यपौ इति स्यात् किन्तु अपपरि इति कथं नाम द्वन्द्वे घि इति सूत्रेण घिसंज्ञा निमित्तत्वेन आश्रित्य पूर्वनिपातः कुतः न कृतः परिशब्दस्य इति प्रश्नः। समाधानम् उच्यते सत्यं भौदुक्तरीत्या द्वन्द्वे घि इति सूत्रानुसारेण परिशब्दस्य पूर्णिपातः प्राप्नोति किन्तु घ्यन्तादजाद्यन्तं विप्रतिषेधेन इत्येकं वार्तिकम्। अजाद्यन्तं नाम आदिश्च अन्तश्च आद्यन्तौ। इदानीम् अत्र अर्थः कः इत्युक्ते अजाद्यन्तम् अजादिः नाम वस्तुतः एवं रीत्या तत्र अर्थः उक्तः पूर्व आरुद्धमेव आदिश्च अन्तश्च अनयोः समाहारः आद्यन्तम्। अच् यत्र आदिः भवति अच् यत्र अन्तो भवति अजाद्यन्तम्। अचः आद्यन्तम् अजाद्यन्तम्। इदानीम् अप परि इत्यनयोः द्वयोः विषये पश्यामः। अप इति शब्दः अजादिश्च भवति अजन्तश्च भवति। परि इति तु अजन्तं भवति किन्तु अजादिः न भवति इति हेतोः घ्यन्तात् नाम घिसंज्ञकापेक्षया अजाद्यन्तं यत्पदं तस्य पूर्णिपातो भवति इत्युक्तत्वात् अपा इत्यस्य अजाद्यन्तस्य शब्दस्य पूर्णिपातः क्रियते। यथा इन्द्राग्नि तत्रापि एवमेव अग्नि इन्द्र यद्यपि अग्नि इन्द्र इन्द्रशब्दस्य यत्र पूर्णिपातः भवति अग्निशब्दस्य न भवति इति। इदानीं हरिप्रतियोगिक भक्त्यभावसमानाधिकरणः संसारः अप हरेः संसारः परि हरेः संसारः इत्यत्र अयं बोधः। हरिप्रतियोगिक भक्त्यभावसमानाधिकरणः संसारः। पूर्वं किमुक्तं सूचीकटाहन्यायेन अपपरि इत्यनयोः विषये आदौ प्रस्तावना क्रियते अनन्तरम् आङ् इत्यस्य विषये प्रस्तावना। इदानीं कटाह निर्माणवत् आङ् योगे तत्र विचारः क्रियते। आ मुक्तेः संसारः इति उदाहरणम्। अत्र स्वं मुक्तिः स्वोत्तरकालः मुक्त्यनन्तरकालः। नागेशोपाध्यायेन किमुक्तं स्वोत्तरकाल इत्युक्तम्। अतः अत्र स्वशब्देन मुक्तिः गृह्यते। स्वोत्तरकाल इति शब्देन मुक्त्यनन्तरकालः गृह्यते। एतत् किं जातं मुक्ति तदनन्तरकालयोः स्वप्रागभावाधिकरणकालभवः इत्युक्ते उभयप्रागभावाधिकरणकालभवः। मुक्ति तदनन्तरकाल उभयप्रागभावाधिकरणकालभवः तत्समभिव्याहृतपदार्थः संसारः। तदनधिकरणत्वं कालमर्यादात्वं नाम। पूर्वं नागेशोपाध्यायैः कालगतमर्यादात्वञ्च एवं रीत्या आरब्धं स्वोत्तर इति। अत्र मुक्तिपदं मुक्तिकालपरं नाम आ मुक्तेः संसारः इत्यत्र मुक्ति इति यत् पदं वर्तते मुक्ति नाम मुक्तिः इति साक्षात् अर्थः मुक्तिकालः इति अर्थः लक्षणे। कालस्य क्रियामात्रपरिच्छेदकत्वात् अयम् अर्थः ग्राह्यः। एवञ्च मुक्तेः मुक्तेः संसारः इत्यत्र मुक्तिशब्दोत्तरं या पञ्चमी मर्यादा मर्यादिभावः पञ्चमीविभक्तेरर्थः। तथा च मुक्तिमर्यादाकः अयं संसारः इति बोधः। शङ्का अत्र कृता भोः संसारे व्यापकतायाः प्रतीतिः कथम् इति। समाधानम् उच्यते संसारे व्यापकतायाः प्रतीतिः कथमित्युक्ते
शाब्दी प्रतीतिः तत्र न भवति किन्तु अर्थात् सिद्ध्यति। कथं? मुक्तिकाल प्रागभावाधिकरण निरूपित तद्भिन्नकाल अवृत्तित्व विशिष्ट व्यापकता बोधः इति यः बोधः अस्ति अयं बोधः आर्थः भवति न तु शब्दः। कोऽर्थः इति चेत् मुक्ति प्रागभावाधिकरणकाल निरूपिता तद्भिन्नकाल अवृत्तित्व रूपा च या व्यापकता। नाम जाग्रत्तया पश्यन्तु, मुक्ति प्रागभाव अधिकरणकाल निरूपिता, मुक्तेः प्रागेव अयं संसारः, मुक्ति प्रागभावाधिकरण काल निरूपिता तद्भिन्नकाल अवृत्तित्व रूप। नाम मुक्तेः पर्यन्तं सांसारिकः कालः यः आसीत् तद्भिन्नकाल अवृत्तित्व रूपा च या व्यापकता तादृशव्यापकतायाः लाभस्तु अर्थात् सिद्ध्यति न तु शब्दात् इत्यर्थः। एतदर्थद्योतक यावच्छब्दयोगे तु एतावता किं जातम्? आ मुक्तेः संसारः इत्यत्र पंचमी विभक्तिः उक्ता, पंचम्यपाङ् परिभिः। इदानीम् एतदर्थक इत्युक्ते मर्यादार्थद्योतक यावच्छब्दयोगे तु ततोऽन्यत्रापि दृश्यते इति द्वितीया। कार्तिक्याः वैशाखीं यावत् शीतम् इति यथा प्रभृत्यर्थयोगे पंचमी कार्तिकी प्रभृति वैशाखी मर्यादाकं शीतम् इत्यर्थः। शीते कार्तिक्यादि वैशाखी पूर्वतिथ्यन्तकाल निरूपित तद्भिन्नकाल अवृत्तित्व समानाधिकरणव्यापकता बोधस्तु आर्थः पूर्वमुक्तं तद्वत्। व्यापकत्वम् अन्यत्र उक्तदिशा ऊह्यम् इति। अत्र आदौ किञ्चित् स्थूलतया उच्यते। आमुक्तेः संसारः इत्यत्र आङ्गः योगे मुक्तिशब्दात् पञ्चमी विहिता, किन्तु मर्यादायामर्थे यावत् इति शब्दः वर्तते। तद्योगे तु पञ्चमी नास्ति, ततोऽन्यत्रापि दृश्यते वार्तिकेन द्वितीया भक्तिः भवति इति विवरिष्यते। मर्यादार्थक यावच्छब्दयोगे ततोऽन्यत्रापि दृश्यते इति द्वितीया। नाम कारकप्रकरणे एव द्वितीया भक्त्यर्थविचारावसरे उभसर्वतसोः कार्या धिगुपर्यादिषु त्रिषु द्वितीयाम्रेडितान्तेषु ततो अन्यत्रापि दृश्यते इत्येवं उभयतः कृष्णं गोपाः सर्वतः कृष्णं गोपाः उपर्युपरिलोकम् अध्यधलोकं हरिः अधोधो लोकं हरिः इत्येवमादिषु तत्र द्वितीया भक्तिः प्रदर्शिता। एतावत् स्वेव स्थलेषु इति न, ततो अन्यत्रापि इयं द्वितीया भक्तिः दृश्यते। अन्यत्रापि इत्यत्र अन्यत्र शब्दं यावच्छब्दयोगेऽपि द्वितीया भक्तिर्भवति। यथा उदाहरणं कार्तिक्याः वैशाखीं यावत् शीतम्, अत्र यावच्छब्दयोगमाश्रित्य वैशाखी इति शब्दात् द्वितीया भक्तिः भवति। अनन्तरं कार्तिक्याः इत्यत्र पञ्चमी, इयं पञ्चमी कथमित्युक्ते अतीते पाठे अधीतं प्रभृत्यर्थयोगे पञ्चमभक्तिर्भवति यथा भाष्यकारणं प्रयोगात्। तद्रीत्या अत्र विभक्तिद्वयस्य विचारः। कार्तिक्याः इत्यत्र पञ्चमी तु प्रभृत्यर्थयोगे पञ्चमी, वैशाखीम् अत्र द्वितीया तु यावच्छब्दयोगे ततोऽन्यत्रापि दृश्यते इति वचनेन द्वितीया भक्तिः। वैशाखी पदं लक्षणया तत्पूर्वतिथिबोधकम्। कार्तिक्याः वैशाखीं यावदित्यत्र नाम तत्पूर्वतिथिबोधकम् इत्युक्ते वैशाखमासस्य आरम्भात् प्राक् या तिथिः तत्र इति। शीते व्यापकता प्रतीतिश्च इतः पूर्वमेतादृशमागतं। कार्तिक्यादि वैशाखी पूर्वतिथ्यन्तकाल निरूपित
तद्भिन्नकाल और्तित्व समानाधिकरण व्यापकता बोध स्वार्थ। यथा पूर्वम् आमुक्तेः संसारः इत्यत्र यथा उदाहरणमुक्तं, या प्रक्रिया प्रदर्शिता, यः समन्वयः उक्तः, सैव समन्वयः अत्रापि। एवं स्थिते प्रयागात् प्रभृति आकाश्यावृष्टो देवः इति प्रयोगः। अत्र देशः मर्यादा, इदानीं कालकृतमर्यादा विचारता, सम्प्रति देशकृतमर्यादा। देशमर्यादात्वञ्च पुनः पुनः पश्यन्तु, पूर्वमुक्तं कालकृतमर्यादात्वञ्च देशकृतमर्यादात्वञ्च, प्रक्रिया तत्रापि स्वस्वोत्तरकालयोः इत्युक्तम्, अत्र स्वस्वोत्तरदेशयोः इत्येवं रीत्या तत्र उच्यते। स्वस्वोत्तरदेशयोः प्रयाग तदाद्यन्तकाल देशवृत्ति समभिव्याहृत पदार्थ वृष्ट्याद्यनधिकरणत्वं प्रयागादि काशी मर्यादा वृष्टिकर्ता देवः इति बोधः। वृष्टौ इदमपि पूर्वदेव, वृष्टौ प्रयागादि पश्चिमदेश निरूपित स्वभिन्न आवर्तित्व समानाधिकरण व्यापकता बोधस्तु वृष्टौ अयं बोधस्तु अर्थः। तदेव आमुक्तेः संसारः इत्यत्र यथा बोधः, यथा समन्वयः, यथा अर्थः, प्रकृतेपि तादृश एव अर्थः भवति। कुत्र इत्युक्ते प्रयागात् प्रभृति आकाश्यावृष्टो देवः। सम्प्रति अस्माकम् अपेक्षा वर्तते आकाश्यावृष्टो देवः, नाम तत्र मर्यादा बोधकः भवेदिति हेतुः प्रयागात् प्रभृति इत्युक्तम्। एवम् सकलात् ब्रह्म नाम अभिविध उदाहरणं दीयते। आङ्द्योत्यः अभिविधिरूपः सम्बन्धः पञ्चम्यर्थः, सकलव्यापकं ब्रह्म इति बोधः। सोऽपि द्विविधः, कालिकः दैशिकश्च। आद्यो यथा कार्तिक्याः चैत्रं यावत् शीतं, कार्तिकी प्रभृति चैत्रान्तकालव्यापकं शीतमिति बोधः। चैत्रपदं तदनन्तरकालपरम्। अत्र पूर्वं लघुव्याख्यानोक्तम् सकलात् ब्रह्म इत्युक्ते सकलम् अभिव्याप्य, तदेव अभिविधि इत्युक्ते। आङ्द्योत्यः अभिविधिरूपः सम्बन्धः अत्र पञ्चम्यः अर्थः। सकलात् ब्रह्म इत्यत्र आङ् इति अव्ययेन कर्मप्रोचिने सम्यकेन शब्देन यः अभिविधिः अर्थः बोध्यते, स एव अत्र पञ्चम्या अपि बोध्यते। तथैव आङ्द्योत्यः अभिविधिरूपः सम्बन्धः पञ्चम्यर्थः। बोधः कथम् इत्युक्ते सकलव्यापकं ब्रह्म। सकलात् ब्रह्म इत्युक्ते सकलव्यापकं ब्रह्म इति बोधः। सोऽपि इत्युक्ते सः अभिविधिरपि द्विविधः। यथा पूर्वं सा द्विविधा, मर्यादा द्विविधा इत्युक्तं, कालकृता देशकृता इति। तद्रीत्या कालिकः अभिविधिः, दैशिकः अभिविधिः। काले भवः कालिकः, देशे भवः दैशिकः। आद्यः यथा नाम कालकृत अभिविधिः, यथा इत्युक्ते कालविषयकः। कार्तिक्याः चैत्रं यावत् शीतं नाम चैत्रमासेऽपि शीतम् इत्यर्थः। पूर्वं किं कृतं, तत्र यावत् शब्दः तत् पूर्वपर्यन्तः, अत्र तु परपर्यन्तः। कार्तिकी प्रभृति चैत्रान्तकालव्यापकं शीतं, चैत्रपदं तदनन्तरकालपरम् इति। तत्र तु पूर्वकालपरम् इत्युक्तम्, अत्र तत्र मर्यादा इत्यर्थ इति हेतोः पूर्वकालः परः, अत्र तु अभिविधिः इत्यर्थस्य हेतोः तदनन्तरकालपरः इति। अन्त्यो यथा नाम दैशिकः अभिविधिः यथा काशीतः पाटलिपुत्रं यावत् वृष्टो देवः। अत्रापि एवं काशीतः पञ्चमी, पाटलिपुत्रं यावत्, यावत् शब्दः द्वितीय, वृष्टो देवः। काशी प्रभृति पाटलिपुत्रान्तदेशव्यापकत्वं वृष्टौ प्रतीयते। अनयोः तात्पर्यवशात् कदाचित् व्यापकत्वं तद्भिन्नकाल आवर्तित्वविशिष्टं तद्भिन्नदेश आवर्तित्वविशिष्टञ्च प्रतीयते। कथं? तात्पर्यवशात्। तात्पर्यवशात् वक्तुः तात्पर्य आशयादित्यर्थः।
अत्र प्रश्नः सामान्यरूपेण व्यापकता पञ्चम्यर्थः तथा च कुत्र वा कालिकः अभिविधिः कुत्र वा दैशिकः इति कथं वा ज्ञायते इति प्रश्नः। समाधानम् उच्यते कालिकदैशिकव्यापकत्वयोः मध्ये भवदुक्तं सत्यं तात्पर्यवशात् वक्तुः तात्पर्यवशात् शीतवृष्ट्यादिबोधकपदप्रयोगरूपात् कदाचित् व्यापकत्वं तद्भिन्नकाल और्तित्वविशिष्टं तद्भिन्नदेश और्तित्वविशिष्टं च कथं प्रतीयते इत्युक्ते वक्तुः तात्पर्यवशात् कुत्र वा कालिकः अभिविधिः कुत्र वा दैशिकः अभिविधिः स्पष्टं ज्ञायते एव। अनया रीत्या अस्मिन् पाठे अतीतपाठस्य प्रस्तावना एवं एतत्पाठसम्बद्धः उपोद्घातः एवं अत्र पाठे अंशद्वयत्वेन विभागः कृतः। बहिःशब्दयोगे पंचमे सिद्धिप्रकारः कथम् इत्युक्ते ज्ञापका सिद्ध्यति अपपरिहरिञ्चः पंचम्या इति सूत्रेण पंचम्यन्तेन योगे बहिःशब्दस्य अविभावसमस्यविधाना ज्ञापकात् बहिःशब्दयोगे पंचमी इति पंचमे सिद्धिप्रकारः प्रदर्शितः। पंचम्यपाङ् परभिः इति सूत्रस्य आदौ लघुव्याख्यानं कृतं तदनन्तरं लघुमञ्जूषारीत्या एतत् सूत्रार्थः विचारितः। मर्यादा द्विविधा इति कालकृता मर्यादा एवं देशकृता मर्यादा इति एवम् अभिविधिरपि कालकृतः अभिविधिः देशकृतः अभिविधिः इति द्विविधः भवति। इत्येवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारिताः इति शम्।